వెంకటపతేర్విష్ణు పరాం ప్రేయసి తద్వక్షస్థల నిత్యవాస రసికాం తత్క్షాంతి సంవర్ధిని పద్మాలంకృత పాణి పల్లవయుగాం పద్మాసనస్థాం శ్రియం వాత్సల్యాది గుణోజ్వలాం భగవతి వందే జగన్మాతరం పద్మావతి పాహి అలమేల్ మంగ పద్మనాభ ప్రియ అలమేల్ మంగ పద్మోద్భవ పాహి అలమేల్ మంగ పద్మాలయ పాహి అలమేల్ మంగ అలమేల్ మంగ అలమేల్ మంగ పాహి హరి ప్రియే అలమేల్ మంగ అలమేల్ మంగ అలమేల్ మంగ పాహి మాం పాహి అలమేల్ మంగ సుప్రసన్న పాహి అలమేల్ మంగ సముద్రతనయ పాహి అలమేల్ మంగ సురపూజిత పాహి అలమేల్ మంగ సరోజహస్తాదేవి అలమేల్ మంగ అలమేల్ మంగ అలమేల్ మంగ పాహి హరి ప్రియే అలమేల్ మంగ అలమేల్ మంగ అలమేల్ మంగ పాహి మాం పాహి అలమేల్ మంగ ఓం నమో భగవత్యై జగన్మాత్రే నమో నమః. శుభోదయం. శుభాన్ని కలిగించేటువంటి చక్కని శ్రీ క్రోధినామ సంవత్సరం ఉత్తరాయణం శిశిర ఋతువు మాఘమాసం శుక్లపక్షంతో కూడినటువంటి తృతీయ తిథిపూర్వకంగా సాగుతూ ఉండేటువంటి చక్కని శనివారం నాడు అద్భుతమైనటువంటి సువర్ణముఖరి నదీ తీరంలో ఏర్పడినటువంటి శ్రేష్టమైన పద్మ సరోవరంలో ఆవిర్భవించినటువంటి దివ్యసుందరి పద్మావతి మంత్రమూర్తి తమ యొక్క తిరుచుకనూరు దివ్యక్షేత్రంలో అదిగో అంగరంగ వైభోగంగా అద్భుతమైనటువంటి పాంచరాత్ర ఆగమ విధాన విశేషం చేత నిర్వహించుకుంటూ ఉన్నటువంటి నిత్య తిరు కళ్యాణోత్సవం అదిగో కైంకర్యపరులు అమ్మవారి యొక్క దివ్యమైన కళ్యాణ విశేషాన్ని జయాసూత్రవతి సమేతంగా సాగేటువంటి విశ్వక్సేన ఆరాధనతో కార్యాన్ని ఆరంభిస్తూ ఉన్నారు. తారహారి మనోహారి తారహారి మనోహారి కుచకుంభ విభూషితా రత్నాంగదాది లలిత రత్నాంగదాది లలితకర పద్మచతుష్టయాం. అమ్మవారు శక్తి రూపంగా చూచినప్పుడు ఏమాత్రం అతీంద్రియమైనటువంటి స్వరూపం కనబడదు, వినబడదు, ఇంద్రియాలకు అతీతమైనది శక్తి. అటువంటి మూర్తి అద్భుతమైనటువంటి సాకారంగా ఆవిర్భవించి అదిగో స్వర్ణ సింహాసనం మీద స్థిరంగా ఉంటూ కళ్యాణం స్వీకరిస్తున్నారు. దర్శిద్దాం, ఆశీస్సులు అందుకుందాం. ఇందిరారమణ గోవింద గోవింద. స్వస్తిర్మానుషేభ్యః ఊర్ధ్వంజిగాతు భేషజాన్నో అస్తద్విపదే చతుష్పదే. ఓం శాంతి శాంతి శాంతి.
ॐ प्रजापतिरिति प्रजापतिः प्रजा इति प्रजाः सृष्ट्वा प्रेणा अनुप्रेति अविशदेताभ्यः पुनः सम्भवितुमिति सम्भवितुं न शक्नोति सः ब्रवीतेरध्नवते इति सहायः माहितः पुनः सञ्चिनवदिति सञ्चिनवते इति तं देवाः समिति अजन्वन् तदा वीते आध्रवन्ने यत् समजन्वन्निति जन्मन्ने तदेजित्यस्यादित्यत्वमिति जित्यात्वं यः एवं विद्वान् अग्निमुचिनोते रुध्नोति एवाकस्मै गाम् अग्निः क्रियते आहुः अग्निवानित्यग्निवान् असानीति वै अग्निः क्रियते अग्निवानित्यग्निवान् भवति अस्मै गाम् अग्निः क्रियते इति आहुः देवाः महावेदम् वै अग्निः क्रियते विदुः येनमो देवाः तस्मै अग्निः क्रियते इति आहुः गृही असानी इति वै अग्निः क्रियते गृही एव भवति तस्मै अग्निः क्रियते इति आहुः पशुमानिति पशुमान् असानी इति वै अग्निः क्रियते पशुमानिति पशुमान् एव भवति कस्मै अग्निः क्रियते इति आहुः सप्ता महापुरुषाः वै अग्निः क्रियते त्रयः प्राञ्चः त्रयः चित्यः आत्मा सप्तमः एतावन्तः एवाय नमः पिण्डलोके उपेति जीवन्ति प्रजापतिः अग्निम् अधिदेवतां पृथिवी अब्रवीते नामये अग्निम् अदिति महाधक्षति अधिदक्ष्यमानेत्यति दक्ष्यमानामीति भविष्यति सः पापीयाने भविष्यति इति सः अब्रवीत् तथा अहं करिष्यामि धक्षति इत्यति धक्षति इति सः इमाम् अभीति अपसदे प्रजापतिर्दे प्रजापतिः साधयतु तया देवतया अङ्गिरस्पदे ध्रुवा सीता इति इमां येवाष्टकां कृत्वा उपेति अधत्ता अनुदिदाः चेत्यनुदिदाः जायते प्रदेते अग्निं चिन्वेता तद् अभीति मृषेते प्रजापतिरति प्रजापतिः स्वाहा साधयतु तया देवतया अङ्गिरस्पदे ध्रुवा सीता इति इमां येवाष्टकां कृत्वा उपेति अनदिदाः येत्यनदिदाः जा प्रजापतिरिति प्रजापतिः अकामयता प्रेति जाये जायति सायताम् मुख्यम् अपश्यतां संवत्सरमिति संवत्सरम् अभिभाषतः वै सः तस्मात् संवत्सरमिति संवत्सरम् भार्यः प्रेति एवा जायते तं वधवः अब्रुवन्ने प्रेति त्वम् अजनेताः वयं प्रेति जायामहे इति तं वसुभ्यः प्रेति अयच्छते तं प्रेति अहानि अभिभरोजेन प्रेति यासानि अभिजन्तात्रयत्रिकं ददमिति त्रयः जायस्मादेति अहमिति त्रि अहं भार्यः प्रेति एवा जायते तानि रुद्राः अब्रुवन्ने प्रेति यूयम् अजनेभ्यं वयं प्रेति जायामहे इति तं रुद्रेभ्यः प्रेति अयच्छन्ते तं षड् अहानि अभिभरोजेन त्रीणि जायानि अभिजन्तायत्रिकं ददमिति त्रया त्रिकं ददं तस्मादेषदहमिति षड् अहं भार्यः प्रेति एवा जायते तानि आदित्याः अब्रुवन्ने प्रेति यूयम् अजनेभ्यं वयं प्रेति जायामहे इति आदित्येभ्यः प्रेति अयच्छन्ते द्वादशाहानि येन त्रीणि च शतानि अभिजन्ताय त्रया त्रिकं सुदं सहस्राः द्वादशाहमिति द्वादशाः भार्याः प्रेति एवा जायते तेन वै सहस्रम् असृजन्ता सहस्रमीमिति एवं मुख्यं सहस्रं वेद प्रेति सहस्रं पशून् आप्नोति यजुषा वै
एषा क्रियते यजुषा गच्छते यजुषा वीति मुच्यते यद् मुखा सा वै एषा ये तर्हि यादयाम्नीति यातायाम्नि सा न पुनः प्रयुज्यते प्रायुज्या इति आहो अग्ने युक्ष्व हि ये तव युक्ष्व हि देवहोतमानिति देव होतमान इति उखायां ज्योति तेन एव येनां पुनः प्रेति युङ्क्ते तेन अजातायाम्नि या वै अग्निं योगे आगत इत्यागते जनक्ति युङ्क्ते इञ्जानेषु अग्ने युक्ष्व हि ये तव युक्ष्व हि देवहोतमानिति देव भूतमान इति आह येषा वै अग्नेः योगः तेन एव येनं युङ्क्ते इञ्जानेषु अवाजिनगति ब्रह्मावाजिनः वदन्ति न्यङ्गे अग्निः चेतव्याः उत्तानाः इति वयसां वै एषः प्रतिमयेति प्रतिमया आचीयते यत् अग्निः यत् ज्ञाञ्चां शिनुयात् आहुदय इत्याहुदयः ऋच्छेयुः यद् उत्तानमित्युत्तानं नापतितं अद्वर्गैकसुवाक्यः अस्यासात् प्राचीनं तानामित्युत्तानं पुरुषशेषमिति दधाति मुखतः आहुदय इत्याहुदयः रक्षन्ति नामित्युत्तानं शृणुते सुवर्गे इति सुभाग्यः अस्या भवति सौर्या चक्षुः एव अस्मिन् प्रतीति दधाति द्वे इति चक्षुषी इति जुहोति समानां हि चक्षुः समृद्ध्या इति समृद्धे देवासुरा इति देवासुराः संयत्ता इति संयत्ताः आसन्नेते वामां वसुतां नीति अदशराते देवाः वामभृतेति वामाभृताः अवरञ्जतारते वामभृतगिति वामाभृताः वामभृतमिति वामभृते त्वां यत् वामभृतमिति वामाभृतं वदधाति दधाति वामां देवादया वसो यजमानः हिरण्यमोऽग्नि भवति ज्योति वै हिरण्यमोऽग्नि वामं ज्योतिषाय ज्योति वामं यजुर्दे द्वे यजः भवति प्रदेशेत्या इति प्रति आपः वरुणस्यात्रयः विराजामिति वैराजो वदधाति उपेति धत्ते यत् वै असौ रेतः सिद्धति तत् अस्यां प्रतीके तत् प्रेति जायते ताः ओषधयः विरुधा भवन्ति ताः अग्निः अस्ति यः एवं वेद प्रेति एव जायते अन्नादयित्यन्नादः भवति यः रथमायां तस्याः इति उपेति तस्यास्मै एवास्मै समेते रेतः रेतः स्यात् प्रथमायां तस्यादित्याम् अन्याम् उपेति प्रत्यवरोहत इति प्रति अवरोहतः प्रदेनयोः व्रतं यः वै अवतीर्षानमित्यवतीर्षानम् अग्निक्षिनुते अवतीर्षेत्यथा शीर्षा अमुष्मिन् लोके भवति यः शीर्षागतिता शीर्षानम्
ते सशीर्षेति सा शीर्षा अमुष्मिन्ने लोके भवति चित्तिं जुहोमि मनसा कृतेन यथा देवाः इह वयुनस्यावत्मन्ने जुहोमि विश्वकर्मण इति विश्वकर्मणे विश्वा अमर्त्याम हविते सेवामिति स्वयं आत्मनां प्रधायेत्तु बाधाय जुहोति देवै अग्नेः शिरः सुशीर्षामसुता शीर्षाः देवा अग्नें शिनुते शीर्षेतिता अमुष्मिन्ने लोके भवति शीर्षानमिति सा शीर्षानं शिनुते सशीर्षेति सा शीर्षाः एवं वेद स्वर्गायेति सुभागाय वै एषः लोकाय क्रियते यत् अग्निः यस्यायते यथा असुवर्गमित्यसुभाग्यम् अस्यादे स्वर्ग इति सुभाग्यः अग्निः चिदेव वधायेत्युपाधाय अभिदेमसेते चित्तेव अचित्तेव चिनवते वेदे विद्वान् वृष्टाय भाविता विजना राये च नासुपत्यायेति सो अपत्याय देवादिदेव च रास्व अधिदेव वृष्या इति यथा पूर्वमिति यथा पूर्वं येनाः उपेति धत्ते प्रान्तं येन चिनुते सुवर्गे इति सुभाग्यः अस्या भवति इति सुभाग्यः अग्निः देवो वधाय अभिदेमसेते चित्तेव अचित्तेव जनवते वीति विद्वान् वृष्टा इव वीता वृनाथमत्तान् राये च नहासुपत्यायेति सु अपत्याय देवादिदेव च रास्व अधिदेव यथा पूर्वं येनाः उपेति धत्ते प्राञ्चं येनम् चिनुते सुवर्ग इति सुभाग्यः भवति विश्वकर्मेति विश्वकर्माः दिशाम् ఓం నమో భగవత్యై కళ్యాణరూపిణ్యై నమో నమః. చక్కగా కళ్యాణకాంతుడికి తగినటువంటి కళ్యాణకాంతగా భాషించేటువంటి ఆ దివ్యమైనటువంటి మూర్తి అదిగో శ్రేష్టమైనటువంటి తమ యొక్క స్వరూప సౌభాగ్య విశేషంతో ఆ భగవతి స్వామివారి సేవా విశేషాన్ని చక్కగా నిర్వహిస్తూ పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి కైంకర్యపరులు వధూవర పూజాత్మకమైనటువంటి సేవా విశేషాన్ని చక్కగా అందిస్తూ ఉన్నారు. అందుకని ఆ తల్లిని కీర్తిస్తూ సమస్త శాస్త్రాలు సూచించినట్లుగా శుద్ధ సత్వస్వరూపంతో ప్రకాశించేటువంటి అమ్మా మీకు నమస్సుమాంజలులంటూ అదిగో వేదమంత్రయుతంగా అమ్మవారిని సేవిస్తూ ఉన్నారు. పద్మావతీ రమణ గోవింద గోవింద.
दधाति हिरण्येष्टका इति हिरण्या इष्टकाः उपेति दधाति एताभ्यः एव देवताभ्यः नमः करोति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति अग्नौ ग्राम्यान् वसोन प्रेति दधाति शुचा आरण्यान् अर्पयति किं ततः उदिति निगुंसति इति यत् हिरण्येष्टका इति हिरण्याष्टकाः उपदधाति दधाति अमृतं वै हिरण्यम् अमृतेन एव ग्राम्येभ्यः वसुभ्य इति वसुभ्यः भेषजं करोति न येनानेहिनस्ति प्राण इति प्राणः वै प्रथमा स्वयमादृण्येति स्वयम् आदृण्णाव्यान इति वि अनः अपान इत्यपानः तृतीया अनुप्रेति अन्याते प्रथमा स्वयमादृण्णामिति स्वयम् आदृण्णाम् उपधायेत्युपाधाय प्राणेनेति प्राणेन एव प्राणमिति प्राणसमिति अर्थयति वीति अन्याते द्वितीयाः उपधायेत्युपाधाय ज्ञानेनेति वि अनेन एव व्यानमिति वि अनसमिति अर्थयति अपेति अन्यात् तृतीयाम् उपधायेत्युपाधाय अपानेनेत्यपानेन एव अपानमित्यपानसमिति अर्थयति अथो इति प्राणैरिति प्राणैः एव समिति इन्धे भोः भुवः सुवः इति स्वयमादृण्णा इति स्वयम् आदृण्णाः उपेति दधाति इमे वै लोकाः स्वयमादृण्णा इति स्वयम् आदृण्णाः एताभिः खलु वै व्याहृतिभिर्दिव्याहृतिभिः प्रजापतिरिति प्रजापतिः प्रेति अजायता यद् एताभिः व्याहृतिभिर्दिव्याहृतिभिः स्वयमादृण्णा इति स्वयम् आदृण्णाः उपदधातीत्युपादधाति इमान् एव लोकान् उपधायेत्युपाधाय येषु केषु अधिप्रेति जागतेः प्राणायेति प्राणाय व्यानायेति वि अनाय वाचे अपानायेत्यपानाय वाचे त्वा चक्षुषे त्वा दया देवदया अङ्गिरस्वते ध्रुवा सीता अग्निना वै देवाः लोकम् अजिगागं सन्नेते न पतितं न अशक्नुवन्नेते एताः चतस्रः स्वयमादृण्णा इति स्वयम् आदृण्णाः अवश्यन्नेताः दिक्षु उपेति अदधा तेन सर्वतः चक्षुषा सुवर्गमिति सुभागम् लोकम् आयन्ने यत् चतस्रः स्वयमादृण्णा इति स्वयम् आदृण्णाः दिक्षु उपदधातीत्युपदधाति सर्वतश्चक्षुषेति चक्षुषा आजेव तत् अग्निना यजमानः सुवर्गमिति सुभागम् लोकम् येति अग्ने येति याहि वीतये इति आह अक्वता एव येन अग्निं दूतं वृणीमहे इति आह होत्वा एव येन वृणीते अग्निना अग्निः समिति इध्यते इति आह समिति इन्धेः एव येनम् अग्निः वृत्राणि जङ्घणत् इति आह समिद्ध इति संयुद्धे एव अस्मिन् इन्द्रियं ददाति अग्नेः सोमं मनामहे इति आह मनुते एव येनम् एतानि वै अह्नाम् रूपाणि अन्वहमित्यनु अहम् एव येनम् जनुते अवेदि अह्नाम् रूपाणि रुन्धेः ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सज्जात् यादयाम्नीति यादयाम्निः अन्याः इष्टकाः यादयाम्नीत्ययादयाम्नि लोकं प्रणेति लोकं प्रणा इति ऐन्द्राग्नीत्यै इन्द्र अग्निः बृहस्पत्या इति ब्रूयात् इन्द्राग्नि इति इन्द्र अग्नि च हि देवानां बृहस्पतिः च यादयामान इत्ययादयामानः अनुचरवतीत्यनुचरवतिः भवति अजामित्वाये त्यजामि त्वाया अनुष्टुभेत्यनु अन्विति चरति आत्मा वै लोकं प्रणेति लोकं प्रणा प्राण इति प्राणः अनुष्टुभित्यनु सुख तस्मात् प्राण इति प्राणः तस्मात् सर्वाणि अङ्गानि अन्विति चरति ताः अस्य सूददोहस इति सूददोहसः
इति आह तस्मात् परुषि परुषीति परुषी परुषीरसः तथा सोमो श्रीणन्ति वृष्णयः इति आह अन्नमो वै वृष्णि अन्नमो एव अवेति रुन्धेः अर्कः वै अग्निः अर्कः अन्नमो एव अवेति रुन्धेः जन्मन्ने देवानां विशः त्रिषु एति रोचने दिवः इति आह इमान् एव अस्मिः लोकान् ज्योतिष्मदः करोति या वैष्टकानां प्रतिष्ठामिति प्रतिष्ठां वेद प्रतीति एव तिष्ठति तया देवतया अङ्गिरस्वते ध्रुवा सीता इति आह एषा वै इष्टकानां प्रतिष्ठेति प्रतिष्ठायाः एव वेद प्रतीति एव तिष्ठति स्वाहाय वै एषः लोकाय चीयते यद् अग्निः वज्रः एकादशिनी यद् अग्नौ एकादशिनी मिनुयात् वज्रेण येन स्वर्गादिति स्वागात् लोकात् अन्तः दध्यात् यत् न मिनुयात् स्वरुभिरिति स्वरुभिः पशूनिति अर्थयेते एकयोपमित्येकयोपं मिनोति न येनं वज्रेण अन्तर्दधातीत्यन्तः दधाति स्वरुभिरिति स्वरुभिः पशूनिवीति अर्थयति वीति वै एषः इन्द्रियेण वीर्येण विद्यत्तेः यः अग्नें चिन्वन् अधिक्रामतीत्यधिक्रामति ऐन्द्रियार्चा आक्रमणमित्याक्रमणं प्रतीति प्रतीति इष्टकाम् उपेति दध्यात् न इन्द्रियेण वीर्येण वीति रुध्यते रुद्रः वै एषः यत् अग्निः तस्य तिस्रः सर्व्याः प्रतीची तिरश्ची अनूची ताभ्यः वै एषः येति पृच्छते यः अग्निं चिनुते अग्निं चित्वा तिसृधन्वमिति तिसृधन्वम् अयाचितं ब्राह्मणाय दद्यात् ताभ्यः एव नमः करोति अथो यदि ताभ्यः एव आत्मानं निरते यद् तेः रुद्रा पुरः धनुः तद् वादान्विति पातु तेः तस्मै तेः रुद्रा संवत्सरेण संवत्सरेण नमः करोमि यत् तेः रुद्रा दक्षिणा धनुः वातः अन्विति वातो ते तस्मै तेः रुद्रा परिवत्सरेणेति परिवत्सरेण नमः करोमि यत् तेः रुद्रा पश्चात् धनुः तद् वातः अन्विति वातो ते तस्मै तेः रुद्रा इदावत्सरेण नमः करोमि यत् तेः रुद्रा उत्तरादित्यतराद् धनुः तत् वातः अन्विति वातो ते तस्मै तेः रुद्रा इदुवत्सरेणेति दुवत्सरेण नमः करोमि यत् तेः रुद्रा उपरि धनुः वातः अन्विति वातो ते तस्मै तेः रुद्रा वत्सरेण नमः करोमि रुद्राः एषः यत् अग्निसा यथा व्याघ्रः क्रुद्धः तिष्ठति एवं वै एषा एतर्हि सञ्चितमिति अग्नयाः पुरीष्याः प्रविष्टा ఓం నమో భగవత్యై కళ్యాణరూపిణ్యై నమో నమః. చక్కని సుందరాంగిగా స్వామివారి హృదయాన్ని చూరగొన్నటువంటి దివ్యమూర్తి, అద్భుతమైనటువంటి ఆగమ విశేషాన్ని అనుసరించి అదిగో సమస్తమైనటువంటి సాధ్వీమ తల్లులకు కూడా సుఖాన్ని అందించేటువంటి స్వరూపంతో ప్రకాశిస్తున్నటువంటి దివ్యమూర్తి, ఆనందమయిగా ఆనందమయుని హస్తపద్మాన్ని అందుకున్నటువంటి ఆ దివ్యమూర్తి చక్కగా అదిగో పద్మాసనే పద్మహస్తే పద్మావతి నమోస్తుతే సాకార రూపంలో రెండు చేతులలో పద్మాలను ధరించి పద్మహస్తగా పద్మంలో సుఖాసీనురాలుగా చక్కగా కూర్చుని పద్మాసనాసీనగా ఎవరైతే ప్రకాశిస్తున్నారో అటువంటి దివ్యమూర్తి అమ్మా మీకు నమస్సుమాంజలులు అని అంటూ ఆమె యొక్క స్థానాన్ని విస్తరిస్తున్నారు.
కేవలం నీవు ఇక్కడ మాత్రమే మేము చూస్తున్న ఈ ఇంత మాత్రమే చోట్లోనే లేవమ్మా. సర్వహృద్దహరావాసే సర్వపాప భయాపహే అష్టైశ్వర్యప్రదే లక్ష్మీ పద్మావతి నమోస్తుతే. అదిగో ఘంటానాదాలతో కూడినటువంటి విశేషాలతో అమ్మవారి సమస్త హృదయాలలో ప్రకాశించే దివ్యమూర్తిగా ఉపాసిస్తూ అమ్మవారి యొక్క ఆ దివ్య స్వరూపాన్ని ఆరాధిస్తున్నారు. శ్రేష్టమైనటువంటి ఆ మాంగళ్య ధారణ విశేషాన్ని అందిస్తూ అదిగో మంగళ వాద్యధ్వనిపూర్వకంగా వేదమంత్రయుతంగా మాంగళ్య ధారణ నిర్వహించేటానికి సన్నద్ధమవుతున్నారు. ఈయలమేల్ మంగా గుట్టుకలదానికి కోరికే ఫలించును. ఇట్టి గుణవంతురాలు ఈయలమేల్ మంగా గుట్టుకలదానికి కోరికే ఫలించును. ఇట్టి గుణవంతురాలు ఈయలమేల్ మంగా
ॐ ऋष्याः प्रविष्टा इति प्रविष्टाः पृथिवीम् अनुदेशान् त्वम् असि उत्तम इत्युत्तमः प्रीतिनः जीवातवे सुवा आपं हुत्वाः अग्नेः मनसा आपं हुत्वाः अग्नेः तपसा आपं हुत्वाः अग्नेः दीक्षया आपं हुत्वाः अग्नेः उपसद्भिरित्युपसद्भिः आपं हुत्वाः अग्नेः सुत्यया आपं हुत्वाः अग्नेः दक्षिणाभिः आपं हुत्वाः अग्नेः अववृथेनेत्यववृथेन आपं हुत्वाः अग्नेः वशया आपं हुत्वाः अग्नेः स्वगाकारेणेति स्वगाकारेण इति आह एषा वै अग्नेः आप्तिहितया एव एनम् आप्नोति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्या प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा బోనమారగించు మటంచు బడిబడిని కడు విన్నపము సేయగా ఆడబాలసతి బోనమారగించు మటంచు బడిబడిని కడు విన్నపము సేయగా ఉడుగని పరాకుతో నుండి నెచ్చలి మీద ఉడుగని పరాకుతో నుండి నెచ్చలి మీద బడలి పొరగినది నీ పాదంబులానా వనిత భాగ్యంబు దేవర చిత్తము మాకు పని కాదు ఇంక నీ పాదంబులానా అడపంబు సతి వీడేమవతరింపు మటంచు అడరి కపురపు పలుకందియగా అడపంబు సతి వీడేమవతరింపు మటంచు అడరి కపురపు పలుకందియగా కడకంట చూడదిదే కాతాళము మరపో కడకంట చూడదిదే కాతాళము మరపో పడతి ఎప్పుడు
వలదనదు పాలిండ్లపై కొంగు పచరించదు ఆలవట్టము విసరు అతి వలను వలదనదు పాలిండ్లపై కొంగు పచరించదు ఏలాగవును వెంకటేశ నీవే పొడితే ఏలాగవును వెంకటేశ నీవే పొడితే పాలించకున్న నీ పాదం బోలానా
ఓం